मी वैद्य सुश्रुत दिलीप अष्टांग हृदय या संहितेतील सूत्रस्थानातील 5वा अध्याय द्रवद्रव्य विज्ञानीय आपण आता ऐकूया. अष्टांग हृदये सूत्रस्थानम पंचमोऽध्यायः. अथातो द्रवद्रव्य विज्ञानीयमध्यायं व्याख्यास्यामः. इति हस्माहोरात्रे आदयो महर्षयः. अथ तोयवर्गः. जीवनन्तर्पणं हृद्यं लादिबुद्धिः प्रबोधनं तन्वव्यक्तरसंमृष्टं शीतं लघ्वमृतोपमं गङ्गाम्बुनभसो भ्रष्टं स्पृष्टं त्वर्केन्दुमारुतैः हिताहितत्वेतद्भूयो देशकालावपेक्षते. येनाभिवृष्टममलं शाल्यन्नं राजते स्थितम् अक्लिन्नमविवरणै च तत्पेयङ्गाङ्गमन्यथा सामुद्रन्तन्न पातव्यं मासादाश्वयुजाद्विना. ऐन्द्रमम्बुसुपात्रस्थमविपन्नं सदा पिबेत् तदभावे च भूमिष्ठमन्तरिक्षानुकार्यत् शुचिपृथ्वसितश्वेते देशेऽर्कपवनाहतम्. न पिबेत् पङ्कशैवालतृणपर्णापिदास्तृतम् सूर्येन्दुपवनादृष्टमभिवृष्टं घनं गुरु भेनिलैजन्तुमत्तप्तं दन्तग्राह्यतिशैत्यतः अनार्तमै च यद्दिव्यमार्तवं प्रथमै च यत् लूतादितन्तुविणमूत्रविषसंश्लेषदूषितम्. पश्चिमोदधिगः शीघ्रवायाश्चामलोदकाः पथ्यः समासत्ता नद्यो विपरीतास्त्वतोऽन्यथा. उपलास्फालनाक्षेपविच्छेदैः खेदितोदकाः हिमवन्मलयोद्भूताः पथ्यास्ता एव च स्थिराः. कृमिष्णीपदरुत्कण्ठ शिरोरोगान् प्रकुर्वते प्राच्यावन्त्यपरान्तोत्था दुर्नामानि महेन्द्रजाः. उत्तरश्नीपदातङ्कान् संयविन्द्योद्भवः पुनः कुष्ठपाण्डुशिरोरोगान् दोषज्ञः पारियात्रजाः. बलपौरुषकारिण्यः सागराम्बस्त्रदोषकृत् विद्यात्कूपतडागादीन् जाङ्गलानूपशैलतः. नाम्बुपेयमशक्त्या वा स्वल्पमल्पाग्निगुल्मिभिः पाण्डूदरातिसारार्षो ग्रहणीशोषशोथिभिः ऋते शरन्निदागाभ्यां बिभेत् स्वस्थोऽपि चाल्पशः. समस्थूलकृशाभुक्तमध्यान्तप्रथमाम्बुपाः शीतं मदात्ययग्लानिमूर्च्छाच्छर्ति श्रमभ्रमान् तृष्णोष्णदाहपित्तास्रविषाण्यम्बुनियच्छति. दीपनं पाचनं कण्ठ्यं लघूष्णं वस्तिशोधनं हिद्मात्मानानिलश्लेष्म सद्यः शुद्धिनवज्वरे कासामपीनसश्वास पार्श्वरुक्षु च शस्यते. अनभिष्यन्ति लघुचतोऽयं क्वचितशीतलम् पित्तयुक्ते हितं दोषे व्युषितं तत्र दोषकृत्. नारिकेलोदकं स्निग्धं स्वादुवृष्यं हिमं लघु
तृष्णापित्तानिलहरन् दीपनं वसति शोधनम् वर्षासु दिव्यनादे ये परन्तो ये वरावरे इति तोयवर्गः अथ क्षीरवर्गः स्वादुपाकरसंस्निग्धमोजस्यन्दातुवर्धनम् वातपित्तहरं वृष्यं श्लेष्मलं गुरुशीतलम् प्रायः पयोऽत्र गव्यन्तु जीवनीयं रसायनम् क्षतक्षीणहितं मेध्यं बल्यं स्तन्यकरं सरम् श्रमभ्रममदालक्ष्मी श्वासकासात्यत्रुक्षुधः जीर्णज्वरं मूत्रकृच्छ्रं रक्तपित्तं च नाशयेत् हितमत्यज्ञनिद्रेभ्यो गरीयो माहिषं हिमम् अल्पाम्बुपानव्यायाम कटुतिक्ताशनैर्लघु आजं शोषज्वरश्वास रक्तपित्तातिसारजित् ईषद्रूक्षोष्णलवणमौष्ट्रपन्दीपनं लघु शस्तं वातकफानाः कृमिशोफोदरार्शसाम् मानुषं वातपित्तासुरगविघाताक्षिरोगजित् तर्पणाश्चोतनैर्नस्य हरुद्यन्तूष्णमाविकम् वातव्याधिहरं हिद्माश्वासपित्तकफप्रदम् हस्तिन्यः स्थैर्यकृद्बाडमुष्णन्त्वैकशफं लघु शाखावातहरं साम्ललवणै जडताकरम् पयोविष्यन्ति गुर्वामं युक्त्याश्रुतमतोऽन्यथा भवेद्गरीयोऽतिश्रुतं दारोष्णममृतोपमम् अम्लपाकरसङ्ग्राहि गुरूष्णन्दति वातचित् मेधः शुक्रबलश्लेष्म पित्तरक्ताग्निशोभकृत् रोचष्णुषस्तमरुचौ शीतके विषमज्वरे पीनसे मूत्रकृच्छ्रे च रूक्षन्तु ग्रहणी गदे नैवाद्यान्निश नैवोष्णं वसन्तोष्णशरत्सु न नामुद्गसूपन्नाक्षौद्रन्तन्नागृतसितोपलम् न चानामलकन्नापि नित्यन्नो मन्दमन्यथा ज्वरासृक्पित्तवीसर्पकुष्ठपाण्डुभ्रमप्रदम् तक्रं लघुकषायां लन्दीपनं कफवातजित् शोफोदरार्शो ग्रहणी दोषमूत्रग्रहारुचिः प्लीहगुल्मकृतव्यापद्गरपाण्ड्वा मयाञ्जयेत् तद्वन्मस्तु सरं स्रोतशोदिविष्टं भजिल्लघु नवनीतन्नवं रुष्यं शीतं वर्णबलाग्निकृत् सङ्ग्राहि वातपित्तासृक्षयार्षोर्दितकासजित् क्षीरोद्भवन्तु सङ्ग्राहि रक्तपित्ताक्षरोगजित् शस्तन्धी स्मृतिमेधाग्निबलायुः शुक्रचक्षुषाम् बालवृद्धप्रजाकान्तिसौकुमार्यस्वरार्थिनाम् क्षतक्षीणपरीसर्पशस्त्राग्निग्लपितात्मनाम् वातपित्तविषोन्मादशोषालक्ष्मी ज्वरापहम् स्नेहानामुत्तमं शीतं वयसस्थापनं परम् सहस्रवीर्यं विधिभिर्घृतं कर्म सहस्रकृत्
मदापस्मारमूर्च्छाय शिरः कर्णाक्षयो निजान् पुराणे जयति व्याधीन् व्रणशोधनरूपणम् बल्यः किलाटपीयूष कूर्चिकामोरणादयः शुक्रनिद्रा कफकराविष्टम्भिगुरुदोषलाः गव्ये क्षीरवृते श्रेष्ठे निन्दिते चाभिसम्भवे इति क्षीरवर्गः अथेक्षुवर्गः इक्षुः सरुः गुरुस्निग्धो ब्रूहणः कफमूत्रकृत् वृष्यः शीतोऽस्रपित्तघ्नः स्वादुपाकरसोरसः सोऽग्रेसलवणोदन्तपीडितः शर्करासमः मूलाग्रजन्तुजग्धादिपीडनान्मलसङ्करात् किञ्चित्कालं विधृत्या च विकृतिं याति यान्त्रिकः विदाही गुरुविष्टम्भीतेनासौ तत्र पौण्ड्रकः शैत्यप्रसादमाधुर्यैर्वरस्तमनुवांशिकः शतपर्वककान्तार नैपालाद्यास्ततः क्रमात् सक्षारः सकषायाश्च सोष्णः केचित् विदाहिनः फाणितङ्गुर्वपिष्यन्ति च यकृन्मूत्रशोधनम् नातिश्लेष्मकरोधौतः सृष्टमूत्रशकृद्गुणः प्रभूतकृमिमज्जासृं मेदो मांसकफोपरः हृद्यः पुराणः पथ्यश्च नवश्लेष्माग्निसादकृत् वृष्यः क्षीणक्षतहिता रक्तपित्तानिलापहाः मत्स्यण्डिकाखण्डसितः क्रमेण गुणवत्तमाः तद्गुणातिक्तमधुरा कषायाया सशर्करा नाहतृच्छर्दिमूर्च्छासृक्पित्तग्न्यः सर्वशर्कराः शर्करेक्षुविकाराणां फाणितै च वरावरे चक्षुष्यैच्छेद्यतृक्ष्णेष्म विषहितमास्रपित्तनुत् मेहकुष्ठकृमिच्छर्दिश्वासकासातिसारजित् व्रणशोधनसन्धानरोपणं वातलं मधु रूक्षं कषाय मधुरं तत्तुल्या मधुशर्करा उष्णमुष्णार्तमुष्णे च युक्तै चोष्णैर्निहन्ति तत् प्रच्छर्दने निरूहे च मधूष्णं न निवार्यते अलब्धपाकमाश्वेव तयोर्यस्मान्निवर्तते इतीक्षुवर्गः अथ तैलवर्गः तैलं स्वयोनिवत्तत्र मुख्यन्तीक्ष्णं यवायि च त्वग्दोषकृतचक्षुष्यं सूक्ष्मोष्णं कफकृन्न च कृशानां ब्रूहणायालं स्थूलानां कर्शनाय च बद्धविट्कं कृमिघ्नै च संस्कारात् सर्वरोगचित् सतिक्तोषणमैरण्डं तैलं स्वादुसरङ्गुरु वर्ध्मगुल्मानिलकफानुदरं विषमज्वरम् रुक्षौफौ च कटीगुह्य कोष्ठप्रोष्ठाश्रयौ जयेत् तीक्ष्णोष्णं पिच्छलं विस्रं रक्तैरण्डोद्भवन्वति कटूष्णं सार्षपन्तीक्ष्णं कफशुक्रानिलापहम् लघुपित्तास्रकृत्कोठकुष्ठार्शो व्रणजन्तुजित्
आक्षं स्वादु हिमङ्केश्यं गुरुपित्तानिलापहम् नात्युष्णन्निं वचन्तिक्तं कृमिकुष्ठकफप्रणुत् उमाकुसुम्भचैचोष्णं त्वक्दोषकफपित्तकृत् वसामज्जा च वातघ्नौ बलपित्तकफप्रदौ मांसानुगस्वरूपौ च विद्यान्मेदो पिताविव इति तैलवर्गः। अथ मध्यवर्गः दीपनं रोचनं मद्यं तीक्ष्णोष्णं तुष्टिपुष्टिदम् सस्वादुतिक्तकटुकम् अम्लपाकरसंसरम् सकषायं स्वरारोग्य प्रतिभावरणकृल्लघु नष्टनिद्रातिनिद्रेभ्यो हितं पित्तास्रदूषणम् कृशस्थूलहितं रूक्षं सूक्ष्मं स्रोतो विशोधनम् वातश्लेष्महरं युक्त्या पीतं पिषपदन्यथा गुरुतद्दोषजननं न वै जीर्णमतोऽन्यथा पेयन्नोष्णोपचारेण न विरिक्तक्षुधातुरैः नात्यर्थतीक्ष्णमृद्वल्पसंभारं कलुषन्न च गुल्मोदरार्शो ग्रहणी शोषरुत्स्नेहनी गुरुः सुरानिलग्नी मेदोसृक्स्तन्यमूत्रकफावः तद्गुणावारुणी हृद्या लघुस्तीक्ष्णा निहन्ति च शूलकासवमिश्वास विबन्धाद्मानपीनसान् नातितीव्रमदालघ्वी पथ्या वैमीतकी सुरा व्रणे पाण्डवामये कुष्ठे न चात्यर्थं विरुध्यते विष्टम्भिनी अवसुरा गुरुवीरूक्षा त्रिदोषला यथा द्रव्यगुणोरिष्टः सर्वमत्यगुणाधिकः ग्रहणी पाण्डुकुष्ठार्षः शोफशोषोदरज्वरान् हन्ति गुल्मकृमिप्लीन्नः कषायकटुवातलः मार्द्वीकं लेखनं मृद्यन्नात्युष्णं मधुरं सरम् अल्पपित्तानिलं पाण्डुमेहार्षः कृमिनाशनम् अस्मादल्पान्तर्गुणं खार्जूरं वातलं गुरु शार्करस्सुरभिस्वादुरुद्यो नातिमदो लघुः सृष्टमूत्रशकृद्वातो गौडस्तर्पणदीपनः वातपित्तकरस्सीदुः स्नेहश्लेष्मविकारः मेधः शोफोदरार्शोग्नस्तत्र पक्वरसो वरः छेदी मध्वासवस्तीक्ष्णो मेहपीनसकासजित् रक्तपित्तकफोत्क्लेदिषुक्तं वातानुलोमनम् वृषोष्णतीक्ष्णरूक्षाम्लं वृत्यं रुचिकरं सरम् दीपनं शिशरस्पर्शं पाण्डुधृक्कृमिनाशनम् गुडेक्षुमध्यमार्द्वीकशुक्तं लघुयतोत्तरम् कन्दमूलफलाद्यै च तद्वद्विद्यात्तदा सुतम् शाण्डाकी चासुतै चान्यत्कालाम्लं रोचनं लघु धान्याम्लं भेदितीक्ष्णोष्णं पित्तपृत्स्पर्शशीतलम् श्रमक्लमहरं रुच्यन्दीपनं वस्तिशूलनुत् शस्तमास्थापने हृत्यं लघुवातकफापहम् एभिरेव गुणैर्युक्ते सौवीरकतुषोदके कृमिरुद्रोगगुल्मार्षः पाण्डुरोगनिबर्हणे
ते क्रमाद्वितुषैर्विद्यात् सतुषैश्च यवः कृते मूत्रङ्गोजाविमहिषी गजाश्वोष्ट्रखरोद्भवम् पित्तलं रूक्षतीक्ष्णोष्णं लवणानुरसङ्कटु कृमिशोफोदरानाः शूलपाण्डुकफानिलान् गुल्मारुचिविषश्वित्र कुष्ठार्ष्यांसि जयेल्लघु तोयक्षीरे क्षुतैलानां वर्गैर्मद्यस्य चक्रमात् इति द्रवैकदेशोऽयं यथा स्थूलमुदाहृतः इति सूत्रस्थाने पञ्चमोऽध्यायः।